हरिः ओम् श्रीगुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 36 श्लोका 2. सत्यं कर्तुम् अथ अर्जुनस्य अथार्जुनस्य सत्यं कर्तुमथार्जुनस्य च वरं तत् शक्तिमात्रा नतं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा नतं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा नतं ब्रह्मद्वेषी तत् अखिलं तदाखिलं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेः भरं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा नतं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा नतं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तत् आत्मजेषु तदात्मजेषु अवरजः तदात्मजेषु तदात्मजेष्ववरजः पित्रोः अधाः सम्मदम् रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा नतं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा नतं ब्रह्मद्वेषी तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले
त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा न तं ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा न तं ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम्